नमः शिवाय। अद्य केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिः आचार्यः श्रीनिवासवर्खेडि महोदयः अमृतविश्वविद्यापीठस्य अमृतपुरीपरिसरे सन्निहितः अस्ति। अष्टादशी प्रकल्पद्वारा क्रियमाणस्य प्रियं वद इत्यस्य प्रकल्पस्य उद्घाटनकार्यक्रमे सम्मिलितुमेव महोदयः अत्र समागतः अस्ति। अहम् अमृतविश्वविद्यापीठपक्षतः प्रोफेसर् श्रीनिवासवर्खेडि महोदयाय हार्दं स्वागतं व्याहरामि। नमस्करोमि, धन्यवादः। अमृतपुरी परिसरे समागत्य अहम् अत्यन्तं प्रसन्नोऽस्मि। इदम् अत्यन्तं पवित्रं क्षेत्रं, विद्याक्षेत्रं, यत्र मातुः भगवत्याः प्रसादेन राष्ट्रस्य अन्ताराष्ट्रीयस्तरस्य च जनाः अत्र आगच्छन्ति, प्रेरणां प्राप्नुवन्ति, प्रेमसन्देशं प्राप्नुवन्ति, ज्ञानसन्देशं प्राप्नुवन्ति। अतः अस्य क्षेत्रस्य सन्दर्शनं मम मोदाय अभूत्। अहम् अत्यन्तं प्रसन्नः अस्मि। अत्र विश्वविद्यापीठस्य परिसरे अद्य प्रियं वद नामकस्य प्रकल्पस्य लोकार्पणमपि भवति। वयं सर्वे अत्र संस्कृतस्य अभिमानिनः सर्वे अत्र समायाताः। भवते धन्यवादः। महान् आनन्दः महोदय। एवं वयं किञ्चित् भवतां जीवनस्य विषये एव प्रष्टुमिच्छामः। वस्तुतः संस्कृतक्षेत्रं प्रति भवतः आगमनं कथम् अभवत्? वस्तुतस्तु मम गृहस्य परिवारस्य वातावरणेव संस्कृतम् आसीत्। मम गृहे पितृपादस्य तत् पितामहस्य संस्कृताध्ययनम् आसीदेव। शिक्षकवृत्तिं स्वीकृत्य ते आसन्। अतः ते स्वगृहे शास्त्राध्ययनं केनचित् करणीयमिति सङ्कल्प्य शास्त्राध्ययनाय मां प्रेरितवन्तः। तेन अहं गुरुकुलं प्रविष्टः। शालां परित्यज्य गुरुकुलं प्रति प्रविश्य 12 वर्षाणि आहत्य 13 वर्षाणि यावत् शास्त्राध्ययनाय अहं गतः। परन्तु मध्ये कालप्रभावेण यथा अन्ये बालाः शालां गच्छन्ति, इंजीनियर् इत्यादिरूपेण वृत्तिं प्राप्नुवन्ति, अतः मम गृहे अहम् एक एव पुत्रः आसम्। अतः मात्रा चोदितः अहम् एतत् कार्यं त्यजामि इति चिन्तितवान्। तत्र कारणीभूतः मम गुरवः। मम गुरवः पेजावरमठाधीशाः। ते मम मातुः, विशिष्य मम पितुः कृते, मातुः कृते एकं पत्रं विलिख्य संस्कृतक्षेत्रे, शास्त्रक्षेत्रे एतादृशः बालः भवेत्, अवश्यं भवेत्, अतः तस्य अध्ययनम् अविरतं भवेत्। भवद्भिः मध्ये एवं विघ्नः न करणीयः, तस्य भविष्यतः दायित्वं मम अस्ति इति तैः पत्रं लिखितं। तदनन्तरं तैः चोदिताः सर्वे मां प्रेषितवन्तः। अहं शास्त्राध्ययनं पूरयित्वा अधुना संस्कृतक्षेत्रे कार्यं करोमि। अतः मम गृहस्य परिवेशः अपि आसीत्, समाजपरिवेशः आसीत्। मम तत्र किमपि महत्त्वं, मदीयं महत्त्वम् इति किमपि नास्ति। परन्तु यत्र अहं संस्कृतक्षेत्रे प्रविष्टः तत्र न केवलं शास्त्राध्ययनं, समाजेपि संस्कृतकार्यं करणीयमिति प्रेरणा तावत् संस्कृतभारत्या मया प्राप्ता। संस्कृतभारत्याः आरम्भकालः, अहं छात्रः आसम्। बेङ्गळूरुनगरे सर्वत्र संस्कृतमयः परिसरः तदानीमेव आरब्धः आसीत्। सर्वत्र उत्साहः सामाजिकेषु छात्रेषु। अहं गुरुकुले अधीयानः आसम्। अस्माकं गुरुकुले संस्कृताध्ययनं प्रचलति स्म, परन्तु संस्कृतभाषणमिति कश्चन विशेषः नासीत्। तत्र अहं बाल्यादेव शास्त्रीमहोदयं जानामि, अनन्तरं जनार्दन हेगडे महोदयः, विश्वासमहोदयः मम गुरुकुले अध्ययनार्थम् आगच्छति स्म। सः ज्येष्ठः, मत्तः ज्येष्ठः आसीत्। अलङ्कारशास्त्राध्ययनार्थं मम गुरोः सविधे अध्ययनार्थम् आगच्छति स्म। अतः अहम् एतान् सर्वान् जानामि स्म। तदानीं संस्कृतपरिसरनिर्माणार्थम् अस्माकं बालानां सर्वेषामपि सङ्कल्पः आसीत्। संस्कृतभारत्याः प्रेरणया एव अस्माकं गुरुकुलेपि छात्रावासे प्रातः प्रायशः घण्टात्रयं यावत् संस्कृतवातावरणं कल्पनीयमिति सङ्कल्पे बालैरेव कृतमेतत् अस्माकं। पुनश्च अस्माकं गुरवः पेजावरस्वामिपादाः संस्कृतभारत्याः तस्मिन् काले तत्र हिन्दूसेवाप्रतिष्ठानस्य
कुलपतयः ते आसन्। अतः तेषां प्रेरणया एव बेङ्गळूरुनगरे अजित्कुमारमहोदयेन ना कृष्णप्पा महोदयेन सङ्घस्य ज्येष्ठैः एते सर्वे संस्कृतभारत्याः अधुनातन कार्यकर्तारः प्रेरिताः आसन्। ततः एव आन्दोलनम् आरब्धम्, अहमपि तत्र अस्मि। एवं वस्तुतः भवतामत्र आगमनं संस्कृतक्षेत्रं प्रति आगमनम् इत्युक्ते तत्तु वस्तुतः अस्माकं प्रेरणा भवति तेन भवताम् आगमनेन इति अहं वक्तुम् इच्छामि। पुनः एकस्मिन् सन्दर्शने भवता एवम् उक्तमासीत् सर्वेषु क्षेत्रेषु संस्कृतं भवेत्, प्रतिक्षेत्रं संस्कृतं नेतव्यम् अस्माभिः। वस्तुतः तेन कः लाभः भवितुमर्हति संस्कृतस्य तथा समाजस्य च? पश्यतु, यथा सर्वेषु तटाकेषु मीनाः भवेयुः। मीनरहितः यदि सरोवरः जलाशयः सः मलिनः भवति। अतः समाजमालिन्यनिवारणाय यथा तटाकेषु मीनाः तथा संस्कृतज्ञाः इति मम मतम्। विभिन्नेषु क्षेत्रेष्वपि अधुना भारतीया दृष्टिः काचित् भवेदिति अस्माकं मतं किञ्चिदस्ति। यतः विकसितभारतं भवेदिति अस्माकं महता सङ्कल्पेन अस्माभिः प्रवृत्तं। परन्तु विकसितभारतं नाम किं? सर्वेषु क्षेत्रेषु भारतस्य विकासः अपेक्षितः। अर्थात् केवलं क्षेत्रविकासेन भारतविकासो न भवति। तत्र भारतीया दृष्टिः भवेत्, तत्र भारतीयं ज्ञानं भवेत्, तदानीमेव तत् क्षेत्रं विकसितभारतं भवितुमर्हति। अतः अहं कथयामि एण्टर्टैन्मेण्ट्, इकनामिक्, एजुकेशन्, अत्र 3 E इति यदुच्यते। अद्य शिक्षाक्षेत्रं बहु महत्त्वपूर्णं। शिक्षाक्षेत्रे संस्कृतं यथा अपेक्षितं तथा नास्ति। इकनामि इति क्षेत्रं यदस्ति तत्र कृषिमारभ्य सर्वाणि अर्थक्षेत्राणि यानि सन्ति, अर्थोत्पादकानि क्षेत्राणि सन्ति, यद् वाणिज्यम् इत्युच्यते, तत्र एकं क्षेत्रं नास्ति। तत्र वाणिज्यक्षेत्रे तत्र वस्तुतः फूड् इण्डस्ट्री, आहारस्य, आतिथ्यस्य, होटेल् इण्डस्ट्री, तदनन्तरम् उद्यमस्य, तदनन्तरं जनाः वैद्यकस्य, सर्वमपि इदानीं वाणिज्यरूपेणैव परिगण्यते। अर्थात् इकनामि अर्थात् अर्थक्षेत्राणि यानि सन्ति तेषु इदानीं पर्यटनक्षेत्रमपि अस्ति। एतेषु सर्वेषु क्षेत्रेषु संस्कृतस्य प्रवेशः कथं भवेदिति चिन्तनीयं। तृतीयं क्षेत्रमस्ति एण्टर्टैन्मेण्ट्। वस्तुतः तत् केवलं वाणिज्योत्पादकं नास्ति। एण्टर्टैन्मेण्ट् इति क्षेत्रं तावत् यदा वाणिज्यं पूर्णं भवति, यः देशः समृद्धः भवति तत्र एण्टर्टैन्मेण्ट् भवति। यत्र समृद्धिरेव नास्ति तत्र मनोरञ्जनं किमपि प्रयोजनकारी न भवति। यस्मिन् क्षेत्रे शिक्षा वर्तते तत्र समृद्धिर्जायते, समृद्धिरस्ति चेत् आनन्दो जायते। अतः आनन्दवातावरणम् एण्टर्टैन्मेण्ट् इति इण्डस्ट्री यद्वर्तते, यस्मिन् देशे समृद्धिर्भवति तत्रैव भवति। तत् काव्यक्षेत्रं वा भवतु, साहित्यक्षेत्रं भवतु, चलच्चित्रक्षेत्रं भवतु। अतः एतानि क्षेत्राणि एण्टर्टैन्मेण्ट् क्षेत्राणि भवन्ति। अतः आनन्दमयकोशः इति यदुच्यते। यथा व्यक्तिगतजीवने कोशाः भवन्ति, अन्नमयकोशः, प्राणमयकोशः, मनोमयकोशः, विज्ञानमयकोशः, आनन्दमयकोशः इति, तथैव राष्ट्रस्तरेपि अस्माकम् एते कोशाः सन्ति। तत्रापि मुख्यतया एतत् कोशत्रयम्। एकं तावत् विद्याक्षेत्रं, द्वितीयम् अर्थक्षेत्रं, तृतीयम् आनन्दक्षेत्रं, रसक्षेत्रम् इत्युच्यते। एतेषु मुख्यतया एतेषु क्षेत्रेषु संस्कृतं विहाय अस्माभिः भारतं वयं निर्मातुं न शक्नुमः। पश्यन्तु, विद्याक्षेत्रे संस्कृतं नष्टं, भारतीयता नष्टा। 5-7 वर्षेभ्यः वयं मेकाले एजुकेशन् आधारेण भारतस्य निर्माणाय प्रवृत्ताः। भारतं सम्पूर्णतः नष्टं, नष्टे भारते इण्डिया निर्माणं जातम्। अतः एजुकेशन् मध्ये यावत्पर्यन्तं संस्कृतद्वारा भारतविद्यानां प्रवेशो न भवति, अतः राष्ट्रीयशिक्षानीतौ इदानीं स्पष्टतया संस्कृतस्य, भारतीयभाषाणां, भारतविद्यानाञ्च समावेशः सर्वेषु क्षेत्रेषु भवेदिति यदुक्तं तत् संस्कृतद्वारा एव भवितुमर्हति। भारतीयभाषाणां विशिष्य संस्कृतस्य आश्रयेणैव एतत् सर्वं भवितुमर्हति इति सर्वथा जनाः अङ्गीकुर्वन्ति। राष्ट्रीयशिक्षानीतौ एतत् उल्लिखितमस्ति। द्वितीयम् एकोनामिक् क्षेत्रं यदस्ति, अर्थक्षेत्राणि, तत्र पर्यटनमस्ति, वैद्यकमस्ति, यत्र अड्वोकेसी
अर्थात् वाक्कीलाः सन्ति, एतेषु सर्वेषु क्षेत्रेषु अपि यदि संस्कृतज्ञाः संस्कृतं नीयते तर्हि तेषु क्षेत्रेषु यद्वा धर्मस्य स्थापनं भवति। इदानीं तेषु क्षेत्रेषु न्यायः नीतिः धर्मः इति नास्ति, तत्सर्वं केवलम् अर्थोपार्जनमस्ति। उदाहरणं कथयामि, क्षेत्रेपि वैद्याः केवलम् अर्थोपार्जनाय कृतश्रमाः कुर्वन्ति चेत् इदानीं का करुणा, का दया, कस्य वा सेवा लभ्येत इति विषये महती चिन्ता वर्तते। तदपि एकम् अर्थक्षेत्रं जातम्। अतः धर्मावलम्बन अर्थक्षेत्रं यदि निर्मातव्यं तर्हि धर्मस्य भाषा संस्कृतं, संस्कृतद्वारा तत्र जनानां चिन्तनं परिवर्तनीयमस्ति। अतः संस्कृतम् अपेक्षितं। न केवलं संस्कृतं धर्माय अपि तु विज्ञानाय अपि। वैद्यकमस्ति, पर्यटनक्षेत्रमस्ति, वाक्कीलक्षेत्रमस्ति, अन्यानि अपि क्षेत्राणि सन्ति। तेषु सर्वेषु अपि क्षेत्रेषु संस्कृतस्य किञ्चित् योगदानं भवितुमर्हति। तत्पृष्ठतः या दृष्टिः, भारतीया दृष्टिः, भारतीयं विज्ञानं यदस्ति तदपि अस्माभिः नेतव्यम्। आयुर्वेदः अस्ति, ज्योतिषमस्ति, वास्तुज्ञानमस्ति, पर्यावरणज्ञानमस्ति। एवं किं नास्ति यत्र यदिह अस्ति तदन्यत्र अन्यः अस्ति न कुत्रचित्। संस्कृते किं नास्ति यत् अस्माभिः आधुनिकक्षेत्रे नेतुं न शक्यते। तर्हि एतद्विहाय यदि वयं तानि क्षेत्राणि पश्यामश्चेत् संस्कृतं विहाय यदि किञ्चित् विज्ञानं यदि क्षेत्रमस्ति तत् क्षेत्रं नीरसं भवति। संस्कृतेन सह तत् सरसं भवति, सविज्ञानं भवति। अतः तदर्थम् अस्माभिः सर्वेषु क्षेत्रेषु तेषां क्षेत्राणां लाभाय संस्कृतं नेतव्यमिति अहं कथयामि। तृतीयम् एण्टर्टैन्मेण्ट् इण्डस्ट्री यद्वर्तते तत्र भाषाः मुख्याः, रसचिन्तनं मुख्यं। प्रायशः रसक्षेत्रे यथा वयं जानीमः भरतनाट्यशास्त्रेपि अस्माकं रसचिन्तनं कृतमस्ति। प्रायशः भारतस्य सौन्दर्यशास्त्रे, अलङ्कारशास्त्रे, साहित्यशास्त्रे च यादृशं चिन्तनं कृतमस्ति तादृशं चिन्तनं जगति कस्मिन्नपि राष्ट्रे संस्कृतिक्षेत्रे न कृतम्। अतः तत्र संस्कृतं किमर्थम् इति प्रश्नः नास्ति, संस्कृतं विहाय तत् कथं जीवति इति प्रश्नः। अतः नीरसं जातमस्ति अधुना एण्टर्टैन्मेण्ट् यद्यपि नवरसाः भवन्ति परन्तु तेषु रसेषु सत्स्वपि जनाः बालाः आनन्दं विना तत्र नीरसतां प्राप्य किमन्यत् इति अन्विष्यन्तः इदानीं मोबैल् मध्ये प्रविष्टाः, तत्रापि रसं न प्राप्नुवन्ति। अतः रसस्य मूलधर्मज्ञानाय संस्कृतम् अवश्यम् अपेक्षितं। चिन्तयामि एतेषु सर्वेषु क्षेत्रेषु यदि इनोवेशन् करणीयमिति इच्छन्ति जनाः, नावीन्यम् इच्छन्ति, अभिनवत्वम् इच्छन्ति, तर्हि संस्कृतं तत्र समर्थम् एकं माध्यमम् इति अहं चिन्तयामि। तेषां क्षेत्राणां लाभाय संस्कृतं, तेन संस्कृतज्ञानामपि लाभः, तेषु क्षेत्रेषु प्रवेशः, तेन संस्कृतस्यापि लाभः विस्तारकारणतः, विकासकारणतः। अतः परस्परं भावयन्तः इदानीम् एतत् कार्यं करणीयमिति मम आशयः। वस्तुतः एतत् सम्बद्धम् अहमपि किञ्चित् वक्तुम् इच्छामि। यतोहि अधुना भवद्भिरुक्तम् एतत् नियमक्षेत्रे अपि संस्कृतस्य योगदानम् इत्यस्मिन् विषये अमृतविश्वविद्यापीठस्य अस्माकं एट्टिमडै कोयम्बत्तूरु परिसरः यः अस्ति तस्मिन् परिसरे अधुनैव अमृता इण्टर्नेशनल् स्कूल् आफ् लॉ इति नियममहाविद्यालयः अस्माभिः अधुनैव आरब्धः अस्ति। सङ्घायप्रमुखाः अत्र आगतवन्तः सन्ति, तावत्पर्यन्तम् अभवत्। पुनः तस्मिन्नपि भारतीयनियमसंहितानां विषये तत्र पाठ्यचर्यायाः संरचना यदा आसीत् तत्र अस्माकं विभागस्य योगदानम्, अमृता स्कूल् आफ् स्पिरिचुवल् एण्ड् कल्चरल् स्टडीस् इत्यस्य योगदानम् अस्ति। अस्माभिः तस्य कार्यं क्रियमाणमस्ति। तत्र स्मृतीनां तादृशानां सर्वेषां विषयाणां सङ्कलनं वयं कुर्वन्तः स्मः इति तदपि अहं विनिवेदयितुम् इच्छामि। अहम् अवश्यम् अभिनन्दामि, यतः विधिक्षेत्रं तादृशमस्ति। नियमक्षेत्रमिति भवता उक्तं, तत् विधिक्षेत्रमिति अस्माकं प्राचीनव्यवहारः। विधिक्षेत्रे अवश्यं संस्कृतस्य भारतीय विधिशास्त्राणामपि विनियोगः करणीयः। तदर्थं भवतः विभागेनापि एतत् कार्यं क्रियते इति श्रुत्वा अहम् अत्यन्तं मुदितः। अस्माकं विश्वविद्यालयेनापि विधिक्षेत्रे LLB कार्यक्रमः आरब्धः संस्कृतज्ञानां कृते। तत्र विशिष्य भारतस्य इतिहासे सर्वप्रथमवारं
बार् कौन्सिल् आफ् इण्डिया द्वारा वर्षत्रयस्य भारतीयविधिशास्त्रविषये LLB कार्यक्रमस्य अनुमोदनं दत्तमस्ति। अतः तदपि भवद्भिः परिशीलनीयं। यः पाठ्यक्रमः निर्मितः तत् मूलतः नूतनः पाठ्यक्रमः, अभिनवः पाठ्यक्रमः। तत्र मीमांसा, न्यायः, धर्मशास्त्रं, स्मृतयः, महाभारतं, रामायणम् इत्यादिकं योजयित्वा अस्माभिः नूतनपाठ्यक्रमः निर्मितः। तदपि भवन्तः पश्यन्तु इति अवश्यं महोदय, तस्मिन् विषये अस्माकं महान् आनन्दः। तस्मिन् विषये अग्रे वयं चिन्तयामश्चेत् संस्कृताध्ययनं ये कुर्वन्ति छात्राः, प्रायः छात्राणां पक्षतः अहं मम प्रश्नं अत्र प्रस्तौमि। संस्कृतक्षेत्रे संस्कृताध्ययनं कृत्वा शिक्षकः भवितुमर्हति यः कोऽपि, परन्तु शिक्षणं विहाय संस्कृतक्षेत्रे उद्योगावसराः के भवन्ति? पश्यतु, धर्मवीरमहोदयेन ब्यूटिफुल् ट्री इति ग्रन्थे भारतस्य शिक्षापद्धतिमाश्रित्य विस्तरः कृतः। ब्रिटिशानाम् आगमनात् पूर्वं भारते या विद्याव्यवस्था आसीत् तत् सर्वे संस्कृतं मातृभाषया संस्कृतं पठन्ति स्म, कौशलमपि अर्जयन्ति स्म, स्वस्वक्षेत्रस्य ज्ञानमपि अर्जयन्ति स्म, मातृभाषामाध्यमेनैव पठन्ति स्म। भारतं तदानीं प्रपञ्चस्य समग्रस्य शिक्षाक्षेत्रे आश्रयः आसीत्। जनाः अत्र अध्येतुम् आगच्छन्ति स्म। तत् अस्माभिः त्यक्तम्। इदानीम् आङ्ग्लेनैव व्यवहारः प्रचलति। संस्कृतं केवलं भाषारूपेण अध्येतव्यमिति आङ्ग्लैः सूचितं, तदनुसारम् अस्माभिः कृतं। शनैः शनैः संस्कृताध्ययनं पार्श्वे कृतम्। अधुना मुख्यधारायां संस्कृतं नास्ति, एवं दशा परिवर्तिता। अतः संस्कृतज्ञानं कुत्र वृत्तिः इत्युक्ते एकः धारणा कल्पिता, संस्कृतम् अधीत्य एते केवलं संस्कृत अध्यापकाः भवितुम् अर्हन्ति इति काचित् धारणा कल्पिता समाजे। पूर्वमपि अत्र संस्कृतं जनाः अधीयते स्म। यदा जनाः पूर्वं संस्कृताध्ययनं प्रचलति स्म तदानीं सर्वत्र वृत्तौ ते गच्छन्ति स्म। वृत्तेः ज्ञानस्य च कः सम्बन्धः इति अधुनापि न गच्छामि। वृत्तेः कौशलस्य महान् सम्बन्धः अस्ति। यस्मिन् क्षेत्रे यादृशं कार्यं कर्तुं कौशलं अपेक्षितं तादृशं कौशलं प्राप्नुयात्। ज्ञानं तावत् जीवनाय, जीविकायै कौशलम् इति स्पष्टं ज्ञानम् अस्ति। परन्तु संस्कृतं पठित्वा केवलं शिक्षकः भवेत् इति कुत्र अस्ति नियमः? इदानीम् आङ्ग्लभाषां सर्वे पठन्ति। किम् आङ्ग्लभाषां पठित्वा सर्वे आङ्ग्लाध्यापकाः भवन्ति? सर्वे मलयाळं पठन्ति अथवा केचन हिन्दीं पठन्ति। किं हिन्दीं पठित्वा केवलं हिन्दी अध्यापकाः मलयाळम् अध्यापकाः भवन्ति? न भवन्ति। मलयाळं पठित्वा कश्चित् चलच्चित्रनिर्देशकः भवति, अपरश्चित् वैद्यः भवति, कश्चित् वकीलः भवति। अतः मलयाळं पठित्वा स्वमातृभाषया अध्ययनं कृत्वा यस्मिन् कस्मिन्नपि क्षेत्रं गच्छति चेत् सः यशस्वी भवति चेत् संस्कृतज्ञः किमर्थं न भवेत्? एषा धारणा भ्रमात्मिका धारणा वर्तते। अतः प्रथमम् अस्माभिः निश्चेतव्यं, संस्कृतक्षेत्रे निश्चयः करणीयः। संस्कृतज्ञः कश्चित् अध्ययनार्थं प्रविशति चेत् अध्यापको भवेयम् इति तस्य मनसि या कल्पना वर्तते सा कल्पना निराकरणीया, नापेक्षितं। सः स्वधर्मानुसारेण, स्वरुच्यनुसारेण, स्वस्य सामर्थ्यानुसारेण यत्किं भवितुमर्हति तत्सर्वं संस्कृते अस्ति। अतः अस्माकं पाठ्यक्रमोऽपि परिवर्तनीयः। संस्कृतक्षेत्रे यः पठ्यक्रमः केवलम् अध्यापकानां निर्माणाय पठ्यक्रमः निर्मितः, सत्यम्। अतः पाठ्यक्रमः परिवर्तनीयः। संस्कृतं सर्वेषु इति यदि अस्माकं घोषणा वर्तते तदनुसारं विविधाः उपक्रमाः अस्माभिः शिक्षाक्षेत्रे करणीयाः। बहवः प्रशासकाः IAS जनाः मां कदाचित् जिज्ञासया कदाचित् अज्ञानेन मां पृच्छन्ति। 20 वर्षेभ्यः अहम् अस्मिन् क्षेत्रे कार्यं करोमि इत्यतः मां कदाचित् पृच्छन्ति। यथा कुलपतिरूपेण नैकसंस्थानेषु कार्यं कृतवान् तदानीं मां पृच्छन्ति स्म, वरखेड़ी जी आपके विश्वविद्यालय के छात्रों का अवसर क्या क्या होते हैं?
what is your matlab employment opportunities and what are the openings for your students इति IAS जनाः मां पृच्छन्ति। तदानीं मया उक्तं 100%। झटिति ते आश्चर्येण पश्यन्ति, छात्राः 100% वृत्तिं प्राप्नुवन्ति। मया उक्तं सत्यं। केचन अध्यापकास्तु भवन्ति, केचन स्वेच्छया स्ववृत्तिं प्रविशन्ति, ज्योतिष्काः भवन्ति, वास्तुविदः भवन्ति, पुरोहिताः भवन्ति, स्वगृहस्य वृत्तिं स्वीकुर्वन्ति, कृषिकाः भवन्ति, अर्चकाः भवन्ति। कोऽपि निर्वृत्तिकः भूत्वा न तिष्ठति इति प्रथमम् उत्तरं। ते झटिति आश्चर्येण पश्यन्ति। मया उक्तं संस्कृतम् अधीत्य इदानीं बालाः वैद्यकम् आयुर्वेदं पठन्ति, वैद्याः सन्ति, अड्वोकेट् अपि जाताः सन्ति, चार्टर्ड् अकौण्टेण्ट् जाताः, सेनायां गताः इत्यपि मया उत्तरं दत्तं। तदानीं तानि पृष्टवन्तः संस्कृतछात्राः एतदपि कर्तुं शक्नुवन्ति, किमर्थं न शक्नुवन्ति? एते कृतवन्तः सन्ति, उदाहरणानि सन्ति। संस्कृतं पठित्वा इदानीं धर्माचार्याः जाताः, नैकपीठानाम् अधीश्वराः जाताः। स्वामी रामदेवः संस्कृतगुरुकुले अधीतवान्, इदानीं जगदेव सः परिवर्तयति योगगुरुः अस्ति। इदानीम् एतेपि महत्त्वपूर्णाः योगगुरवः सन्ति। इदानीम् आचार्य रविशङ्कर महोदयः, सोऽपि संस्कृतछात्रः। एवं के न सन्ति। राजनीतिक्षेत्रेपि संस्कृतज्ञाः बहवः सन्ति। अतः संस्कृतछात्रः कस्मिन् क्षेत्रे गच्छति न गच्छति इति प्रश्नः एव नास्ति, परन्तु संस्कृतक्षेत्रेण एते निर्मिताः सन्ति वा इति प्रश्नः। परन्तु तादृशनिर्माणभूमिः संस्कृते निर्मातव्या अस्ति। संस्कृतछात्राः नैकेषु क्षेत्रेषु गतवन्तः, तत्र यशस्विनः अपि सञ्जाताः इत्यत्र उदाहरणानि बहूनि सन्ति। परन्तु तादृशवातावरणनिर्माणम् अस्माभिः करणीयमस्ति। संस्कृतस्य छात्राणां विश्वविद्यालयेषु एव, महाविद्यालयेषु एव विधि अध्ययनाय, आयुर्वेद अध्ययनाय, ज्योतिषाध्ययनाय, वास्तु आर्किटेक्ट् अध्ययनाय अस्माभिरेव व्यवस्था कल्पनीया इति दृष्ट्या राष्ट्रीयशिक्षानीतौ इदानीम् एका नूतना योजना कृता। सर्वे संस्कृतविद्यालयाः, विश्वविद्यालयाः न केवलं शास्त्रक्षेत्राणि भवेयुः, शास्त्राध्ययनाय भवेयुः, अपि तु मल्टिडिसिप्लिनरी यूनिवर्सिटीस् रूपेण एतेषां परिवर्तनं करणीयमिति निर्णयः कृतः। तदनुसारं पश्यतु, अस्माकं विश्वविद्यालयेषु इदानीं विधिक्षेत्रे, आयुर्वेदक्षेत्रे, ज्योतिष एस्ट्रोनॉमिकल स्टडीज, वास्तु एवं आर्किटेक्ट, इदानीं बीटेक् आरम्भं वयं कुर्मः। बीटेक् अलॉन्ग विथ आर्किटेक्ट एंड वास्तु, बीएससी एमएससी कंप्यूटर साइंस एंड एआई इत्यादिषु विषयेषु इदानीम् अस्माभिः नूतनकार्यक्रमाः आरभ्यन्ते। इदानीम् अस्माभिः बीए सिविल सर्विस स्टडीज इत्यारब्धम्, एलएलबी कार्यक्रमः आरब्धः, आयुर्वेदक्षेत्रे गुरुकुलमहाविद्यालयाः आरब्धाः, किं नास्ति अधुना। अतः आगामिषु 10 वर्षेषु अहं पश्यामि सर्वेषु क्षेत्रेषु संस्कृतछात्राः संस्कृतद्वारा एव, संस्कृतमाध्यमेनैव पठित्वा नानाक्षेत्रेषु कार्यं कुर्वाणाः दृश्यन्ते। परन्तु मानसिक परिवर्तनम् अपेक्षितमस्ति, मानसिकं परिवर्तनम् अपेक्षितमस्ति। छात्राः अत्र ये प्रविशन्ति तेषां मनसि, छात्राः ये प्रविशन्ति तेषां मनसि अत्र अध्यापनवृत्तिः केवलं नास्ति, अन्येषु क्षेत्रेष्वपि मया कार्यं कर्तुं शक्यते इति भावः उत्पादनीयः। तत्तु संस्कृतज्ञेनैव सः भावः उत्पादनीयः इति मम मतं। तदर्थं प्रयासाः चलन्ति। संस्कृतज्ञाः अपि अध्यापकाः स्वरीत्या एव एते भवेयुः इति न चिन्तयेयुः, अपि तु अन्येषु क्षेत्रेषु अपि एते कार्यं कुर्युः इति अस्माकं चिन्तनं भवेत्। एवम् एवं। तत्र अधुना भवता राष्ट्रीयशिक्षानीतेः विषये किञ्चित् तस्मिन् विषये उक्तमासीत्। अतः कश्चन एवं संशयः अस्ति। वस्तुतः राष्ट्रीयशिक्षानीतौ संस्कृतस्य प्राधान्यविषये विशिष्य दक्षिणभारते काचित् शङ्का आसीत्। जनाः एवं चिन्तितवन्तः कदाचित् संस्कृतस्य किं निष्कासनं भवेद् वा, नो चेत् विकल्परूपेण संस्कृतं स्थापयति वा, तेन किं कदाचित् छात्राः अध्ययनं न कुर्युः इति सर्वं। तस्मिन् विषये एस् एन् अकाडेमिशियन् भवतः कः अभिप्रायः इति ज्ञातुमिच्छामः। अत्र विषयद्वयम् अहं प्रस्तोतुमिच्छामि।
राष्ट्रीयशिक्षानीतौ सर्वासां भारतीयभाषाणां समानः अवसरः कल्पितः अस्ति। अतः संस्कृतस्य किं भयं, संस्कृतात् किं भयम् इति चिन्तनीयम्। उभयथापि जनाः भ्रमे सन्ति। केचन संस्कृतात् भयं प्राप्नुवन्ति। मातृभाषया शिक्षणमिति तु स्वीकृतमेव अस्ति। अतः स्थानीयभाषाणां मातृभाषारूपेण प्रयुज्यमानानां स्थानं रक्षितमस्ति। मातृभाषया यदि शिक्षणं माध्यमरूपेणैव मातृभाषायाः प्रयोगः चेत् तर्हि मलयाळभाषायाः, तमिळभाषायाः, हिन्दीभाषायाः, कन्नड, तेलुगु, मराठी भाषाणां स्थानं सुरक्षितं निश्चितं च अस्ति। एषापि धारणा नीतेः अस्ति, सर्वाः भारतीयभाषाः राष्ट्रभाषाः। कापि एका भाषा राष्ट्रभाषा इति नोच्यते। जनानां कश्चन भ्रमः अस्ति। राष्ट्रभाषा इति केवलं हिन्दीभाषा नास्ति। राष्ट्रभाषा तद् राज्यभाषा इत्युच्यते। अयं भ्रमः अस्ति। राज्यभाषा इत्यस्य अर्थः यूनियन् केन्द्रसर्वकारस्य अधिकृतभाषारूपेण हिन्दीभाषा स्वीकृता। तावदेव। तस्य अर्थः भारतस्य सर्वाभिः प्रजाभिः हिन्दीभाषा अवश्यम् अवगन्तव्या इति नास्ति। भारतस्य सर्वाभिः प्रजाभिः स्वमातृभाषया स्वमातृभाषा सम्यक् अवगन्तव्या इत्येव अस्ति। सर्वेषां तत्र अभिमानः अस्ति। बाल्यादारभ्य व्यवहारः अपि अस्ति। मातृभाषया शिक्षणमपि भवति। मातृभाषामाध्यमेनापि शिक्षणं भवति। अतः मातृभाषास्थानं सुरक्षितमस्ति। स्थानीयभाषाणां सुरक्षा प्राप्ता। स्वेच्छया जनाः भाषात्रयं पठितुम् अर्हन्ति। स्वमातृभाषा पठनं भवत्येव। अन्ताराष्ट्रीयस्तरे आङ्ग्लभाषायाः वा, राष्ट्रीयस्तरे हिन्दीभाषायाः वा अथवा संस्कृतस्य वा अध्ययनं भवितुमर्हति। जनानां स्वभावकारणतः अधुना वृत्त्यर्थं वा अन्यकारणतः वा आङ्ग्लभाषायाः स्वीकृतिः तु जाता एव अस्ति। इति तृतीयं स्थानं किञ्चिदस्ति। तृतीयस्थाने या कापि भाषा पठितुं शक्यते चेत् संस्कृतस्य अध्ययनं किमर्थं न स्यात्। परन्तु अत्र संस्कृतस्य चयनं बालेन करणीयं चेत् सामान्यतः संस्कृतस्य चयनं बालः करोति उत पितृभ्यां क्रियते। बालः न करोति, पितरौ कुरुतः। तर्हि समाजे यदि संस्कृतमस्ति तर्हि संस्कृतस्य सहजरूपतया चयनं भवत्येव। अतः समाजे संस्कृतं नेतव्यं। तेन पितरौ निर्णयं कृत्वा बालान् संस्कृतं पाठयन्ति, पितरौ पाठयतः। अतः संस्कृतस्य स्थानमपि समाजस्य हस्ते अस्ति, न तु सर्वकारस्य हस्ते अस्ति। या कापि भाषा कथं किमर्थम् अनिवार्या भवेत्। अहमपि संस्कृतज्ञः। एतादृश नीतिविषयेषु मम योगदानं भवति। अहं भागमपि गृह्णामि। गत 10 वर्षेभ्यः प्राक् शिक्षामन्त्रालयेन 10 वर्षाणां काचित् मार्गदर्शिका निर्मिता। तत्र UGC चेर्मन्, राष्ट्रीय नीति आयोगस्य वैस् चेर्मन्, NCERT चेर्मन् इत्यादयः तस्यां समितौ आसन्। अहमपि आसम्। 4 संस्कृतज्ञाः, अन्ये सर्वे संस्कृतजनाः नासन्। तथापि सर्वे उक्तवन्तः संस्कृतम् अनिवार्यं भवेदिति वयं लिखामः इति। सहस्राधिक मेल्स् द्वारा अस्माकं समितेः पुरस्तात् आग्रहः आसीत् जनानां, सामाजिकानां, विज्ञानक्षेत्रस्य जनानां, प्राध्यापकानां संस्कृतम् अनिवार्यं करणीयं शिक्षाविषये इति। अस्माभिः न इत्युक्तं। संस्कृतं सर्वकारेण अनिवार्यं क्रियते चेत् तत् राजनीतिकं भवति। समाजेन क्रियते चेत् तत् ऐच्छिकं भवति। समाजेन करणीयमिति। इदानीम् आङ्ग्लभाषायाः अनिवार्यता किं समाजेन निर्मिता उत सर्वकारेण निर्मिता? समाजेन निर्मिता। अधुना राष्ट्रीयशिक्षानीतेः कारणतः सर्वासां मातृभाषाणां, भारतीयभाषाणां समानः अवसरः दत्तः अस्ति। दक्षिणदेशेपि मातृभाषा आङ्ग्ल अध्ययनं कृत्वा यद् अवशिष्टं स्थानं तत्र हिन्दीभाषायाः वा संस्कृतस्य वा अध्ययनं ते कर्तुं शक्नुवन्ति। अथवा
भाषान्तरस्य अध्ययनं कर्तुं शक्नुवन्ति। संस्कृतस्य का गतिः इति चिन्तनीया नास्ति। इतोपि अन्यविषयरूपेणापि अन्यस्याः कस्याश्चिदपि भाषायाः अध्ययनं शक्यते। सामान्यतः जनाः छात्राः गणितं पठन्ति, विज्ञानं पठन्ति, सोशल सैन्स् पठन्ति, तत्रापि विषयरूपेण संस्कृतस्य अध्ययनं भवितुमर्हति। अतः समाजहस्ते संस्कृतमस्ति। केनचित् उक्तं हस्ते कीटविशेषं संस्थाप्य केनचित् पृष्टं ज्योतिषविदस्य विधे किं मम हस्ते किम् अस्ति? भवतः हस्ते कश्चन जीवः अस्ति। सः पृष्टवान् एषः जीवः मृतः वा जीवति वा इति। यदि जीवति इति कथयति चेत् तदानीं मारयति, यदि सः मृतः इति कथयति चेत् जीवति पश्यतु भवतः वचनम् असत्यम् इति कथयति। इदानीं संस्कृतस्य स्थितिः समाजस्य हस्ते अस्ति। शिक्षानीतौ नास्ति। शिक्षानीतिः केवलं नीतिमात्रं, तस्य विनियोगः समाजेन क्रियते। अतः यदि संस्कृतं रक्षणीयं न रक्षणीयम् इति समाजः चिन्तयेत्। चिन्तयामि शिक्षाक्षेत्रे संस्कृतं नष्टं न भवति। संस्कृतादपि भयं मास्तु, संस्कृतज्ञानामपि अन्येभ्यः भयं मास्तु। यतः संस्कृतं यदि जीवति तर्हि सर्वाः भाषाः जीविताः। महाभारते रामायणे कस्मिंश्चित् प्रसङ्गे वालिनं क्षम्यतां वाली नास्ति, जाम्बवन्तं पृच्छन्ति इदानीं इन्द्रजितः मोहनास्त्रेण सर्वे कपयः मूर्छिताः, कदा एते उत्तिष्ठन्ति, कथम् उत्तिष्ठन्ति? जाम्बवान् पृच्छति किं हनुमान् जीवति? सत्यं हनुमान् जीवति, तर्हि सर्वे जीविताः। एवं संस्कृतं जीवति चेत् सर्वाः भाषाः जीविताः भवन्ति। संस्कृतं कथं रक्षणीयमिति सर्वमातृभाषाजनैः चिन्तनीयं। तमिळ् वा भवतु, मलयाळं वा भवतु, कन्नडं वा भवतु, आन्ध्रभाषा भवतु, एताभिः सर्वाभिः भाषाभिः तद्विद्भिः अपि चिन्तनीयं। संस्कृतं यदि जीवति तर्हि स्वस्य जीवनमपि अस्ति। तदर्थं संस्कृतं कथं रक्षणीयमिति सर्वेषां चिन्ता भवेत्। इत्युक्ते अस्माकमेव दायित्वं, समाजस्य एव दायित्वं। समाजस्य दायित्वमस्ति। एवञ्च जनान् वयं कथं संस्कृतं प्रति, संस्कृतक्षेत्रं प्रति वा आनेतुं शक्नुमः? वयं तु संस्कृतज्ञाः, संस्कृतस्य अध्ययनं कुर्मः। तत्र विश्वविद्यालयाः सन्ति, महाविद्यालयाः सन्ति, विद्यालयेषु अपि संस्कृतं विद्यते, अध्ययनं कुर्वन्ति। परन्तु सामान्यः यः समाजः अस्ति, समाजे एतस्मिन् विषये संस्कृतम् अस्माभिः किञ्चित् अध्येतव्यम् इति तादृशी भावना समाजे आनेतव्या चेत् कीदृशः प्रयासः अस्माभिः करणीयः अस्ति? पश्यतु, एकं विषयम् अहं कथयामि। वज्रव्यापारिणः सर्वान् नाह्वयन्ति स्व आपणं प्रति। वज्रक्रेतारः केचन एव भवन्ति, ते क्रीणन्त्येव। अतः एतावत्पर्यन्तं विक्रेतॄणां, वज्रविक्रेतॄणां आपणेषु जनानाम् आकर्षणाय कोऽपि उपायः तैः न क्रियते। तैः केवलं तस्व आपणेषु सम्यक् व्यवस्था क्रियते, जनाः आगच्छन्ति। अतः सर्वेषाम् उत्तमपदार्थानां समाजे डिमाण्ड् न्यूनं भवति, परन्तु अपेक्षा कदापि नष्टा भवति इति नास्ति। यदा पर्यन्तं न भवता न भविष्यति। केषुचित् विषयेषु, इदानीम् उदाहरणं कथयामि, वैद्यकविषये सर्वेषाम् आस्पिरेशन् स्यात्। हार्ट् स्पेशलिस्ट् केचन एव भवन्ति, केचनैव अपेक्षिताः। यदि सर्वे हार्ट् स्पेशलिस्ट् भवन्ति चेत् तस्य मौल्यमपि गच्छति। अतः विदुषां संख्या, संस्कृतज्ञानां संख्या, संस्कृतविदुषां संख्या महती नापेक्षिता। केचन अपेक्षिताः। समाजे हार्ट् स्पेशलिस्ट् कति अपेक्षन्ते? तथैव संस्कृतस्यापि शास्त्रविदुषां संख्या महती नापेक्षिता। तदर्थं डिमाण्ड् अपेक्षा नास्ति। केचन भवन्ति, ते कुर्वन्ति, परन्तु समाजे सर्वेणापि प्रचारेण संस्कृतं ज्ञातव्यं। यथा इदानीं जनाः सङ्गीतं जानन्ति। सङ्गीतज्ञः कश्चित् भवति, यः कलावित् भवति, सङ्गीतकलां प्रदर्शयति, तस्य सङ्गीतशास्त्रज्ञानम् अपेक्षितं। परन्तु यः शृणोति तस्य कृते सङ्गीतशास्त्रज्ञानं नापेक्षितं, परन्तु स्वरादिज्ञानम् अपेक्षितम्। अर्थात् सङ्गीतम् आस्वादयितुं यावत् ज्ञानम् अपेक्षितं तावत् ज्ञानं समाजे सङ्गीतस्य वर्तते एव। सङ्गीते रसः अस्ति।
यत्र रसः तत्र जनाः आगच्छन्ति, परन्तु संस्कृते सः रसः अस्ति इति अस्माभिः समाजस्य पुरस्तात् उपस्थापनीयं। मध्ये किं जातं, मध्ययुगे संस्कृतं कठिनं, संस्कृतं विरसं, संस्कृते केवलं मोक्षविषयः अस्ति, संस्कृते निवृत्त्यनन्तरमेव संस्कृतम् अपेक्षितम्, अथवा संस्कृतं वर्गविशेषस्य, संस्कृतस्य प्रयोजनं सामाजिकानां नास्ति, समाजविरोधी अस्ति इत्यादि भावाः प्रसारिताः। तेन कारणेन जनानां मनसि संस्कृतं प्रति कदाचित् आदरो नास्ति, कदाचित् आदरातिशयः अस्ति। आदरातिशयः एतावान् अस्ति, ते संस्कृतस्य समीपं नागच्छन्ति। यथा मन्दिरस्य भगवतः अर्चास्थाने जनाः नागच्छन्ति, किमर्थमित्युक्ते अस्माकं नास्ति, दूरे स्थातव्यम् इति। केचन आदरः वर्तते, आदरातिशयः अस्ति, केषाञ्चन आदरेव नास्ति। परन्तु एतन्मध्ये अस्माभिः कश्चन भावः जागरणीयः, येन संस्कृते रसः अस्ति इति जनानां मनसि ज्ञायते चेत् ते स्वयमेव यावदपेक्षितं तावत् संस्कृताध्ययनं ते कुर्वन्ति। अतः अभिरुचि उत्पादनम् अस्माकं कार्यमस्ति, तावदस्माभिः करणीयं। तदर्थं बहु डिमाण्ड् क्रियेशन् अथवा आकर्षणमिति कृत्वा संस्कृताध्ययनस्य शैथिल्यम् अस्माभिः न सम्पादनीयं। परन्तु सर्वविद्यालयेषु, सर्वमहाविद्यालयेषु, सर्वविश्वविद्यालयेषु संस्कृताध्ययनाय अवसराः विपुलाः कल्पनीयाः। तेन संस्कृताध्ययनाय जनानां सहजतया प्रवृत्तिर्जायते इति मे मतिः। अस्माकं महान् आनन्दः जातः महोदय, एतावत्पर्यन्तं भवताम् इत्युक्ते प्रेरणादायकानि वाक्यानि, पुनश्च समाजस्य विशिष्य संस्कृतजगति ये जनाः सन्ति तेषां संशयानामपि निवृत्तिः जाता इत्येव अहं चिन्तयामि। अहम् अमृतविश्वविद्यापीठपक्षतः प्रोफेसर् श्रीनिवासवर्खेडी महोदयाय धन्यवादान् वितनोमि। धन्यवादः महोदय। धन्यवादः। अन्ते किञ्चित् कथयितुमिच्छामि। अमृतविश्वविद्यापीठेन मातुः भगवत्याः अमृतानन्दमय्याः आदेशेन, निदेशेन, प्रेरणया च बहूनि कार्याणि जायन्ते। अत्र मातुः यः सन्देशः, धर्मसन्देशः, मानवतायाः सन्देशः, प्रेमसन्देशः न तु एकस्य वर्गविशेषस्य कृते, न केवलं भारतीयानां, न केवलं मानवानाम्, अपि तु समग्रप्राणिजातस्य कृते तस्याः एषः सन्देशः इति। सर्वेषु क्षेत्रेषु एषः सन्देशः यथा गच्छेत् तथा तस्याः प्रेरणा, तया प्रेरणया च विश्वविद्यापीठेन सर्वेषु क्षेत्रेषु कार्यं क्रियमाणं वर्तते। सैन्स्, टेक्नालजी, मेडिसिन्, लॉ, मैनेजमेंट, आर्ट्स्, इकोनॉमिक्स्, सोशल साइंस, ग्रामविकासः, समाजविकासः इति कस्मिन् क्षेत्रे अधुना अमृतविश्वविद्यापीठं कार्यं न करोति। अतः ऐ एम वेरी मच हैप्पी, ऐ एम प्लीज्ड टू नोट दैट द यूनिवर्सिटी अंडर द गाइडेंस ऑफ Amma and with her blessings has been doing this great work. तत्रापि सर्वक्षेत्रेषु संस्कृतम् अवश्यं भवेदिति मातुः या इच्छा, तद्वारा अत्र छात्राणां कृते संस्कृताध्ययनाय अवसरः कल्पितः। एतदपि संस्कृतज्ञानां कृते एका प्रेरणा, अन्य विश्वविद्यालयानां कृतेपि एषा प्रेरणा इति अहं चिन्तयामि। अतः अहं मातुः चरणयोः मम संस्कृतज्ञानां पक्षतः, संस्कृतविश्वविद्यालयपक्षतः, मत्पक्षतश्च अहं प्रणामान् निवेदयामि। सर्वेषां कृते एषा प्रेरणा भूयात्, विश्वविद्यापीठस्य यशः वर्धताम्, अन्ताराष्ट्रीयस्तरे संस्कृतोन्नयनाय विश्वविद्यापीठम्, अमृतविश्वविद्यापीठम् एकम् आदर्शस्थानं भवतु इति अहं ज्ञापयित्वा सर्वेभ्यः धन्यवादान् वितीर्य विरमामि। धन्यवादः महोदय।